रणे जित्वा दैत्यान् रणे जित्वा दैत्यान् रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचभिः अपहृतशिरस्रैः कवचिभिः अपहृतशिरस्रैः कवचिभिः रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचभिः रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांश निवृत्तैश्चण्डांस निवृत्तैश्चण्डांस त्रिपुरहर निर्माल्य विमुखैः त्रिपुरहर निर्माल्य विमुखैः त्रिपुरहर निर्माल्य विमुखैः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः निवृत्तैश्चण्डांस त्रिपुरहर निर्माल्य विमुखैः निवृत्तैश्चण्डांस त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः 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 शशिविशदकर्पूरशकलाः शशिविशदकर्पूरसकलाः शशिविशदकर्पूरसकलाः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकलाः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरसकलाः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरसकलाः विलीयन्ते मातः विलीयन्ते मातः विलीयन्ते मातः तव वदनताम्बूलकबलाः तव वदनकाम्बूलकबलाः तव वदनताम्बूलकबलाः विलीयन्ते मातस्तव वदनताम्बूलकबलाः विलीयन्ते मातः तव वदनताम्बूलकबलाः विलीयन्ते मातस्तव वदनताम्बूलकबलाः रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचभिः रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः निवृत्तैश्चण्डांस